भगवते वासुदेवाय। गीताशास्त्रमिदं पुण्यं यः पठेत प्रयतः पुमान् विष्णोः पदमवाप्नोति भयशोकादि वर्जितः। भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। गीताध्ययनशीलस्य प्राणायाम परस्य च नैव सन्ति पापानि पुनर्जन्म कृतानि च। नमो भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। मलनिर्मोचन पुंसा जलस्नानं दिने दिने सकृत् गीताम्भसि स्नानं संसार नरनाशनम्। नमो भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। गीता सुगीता कर्तव्या किमभिः शास्त्र विस्तरैः जाहा स्वयं पद्मनाभस्य मुख पद्मादिनिः श्रुता। नमो भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। भारतापुमृत सर्वस्व विष्णुर्वक्त्रादिनिः श्रुतं गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते। नमो भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। सर्वोपनिषद्गावो दुग्धावपानन्दनः पथो वत्सः सुदुर्भोक्ता दुग्धं गीतामृतं महत्। नमो भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। एकशास्त्रं जगति पुत्रगीतं मे तदेव जगति पुत्र एव एकमन्त्रस्य नामानि जानि कर्मापेक्षं तस्य देवस्य सेवा। नमो भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। श्री आनंद कुमार हरि बोल। नारायण नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वती व्यासं तत् जयमुदीरयेत्। नमो भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। मोकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपात्महमस्ते परमानन्द। ओम नमो भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। निगमं कल्पतरोर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतु भागवतं रसमालयं मुहुरहो रसिकाभिः भावुकः। भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गमम्। ओम नमो भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम्। ओम नमो भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुवन्ति देहि अष्टैः रविदेहि साङ्गपदक्रमोपनिषदैर्गायन्ति जनं सामगाः। भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। ध्यानावस्थितजगतेन मनसा पश्यन्ति यं योगिनो यस्यान्तन विदुः सुरासुरगणाः देवाय तस्मै नमः। भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय स्वाहा। इदं भगवते वासुदेवाय। श्री आनन्द हरि जगत मंगल चंद्रकार हरि। ଚନ୍ଦ୍ରମା ବରୁଣେନ୍ଦ୍ର ପରା ଏଠି ପ୍ରାୟ ବୋଲିଲେ ମୁଁ ନାରାୟଣ ପଢିଲେ ଆଉ ଥରେ ପଢିବା। ନାରାୟଣ ନମସ୍କୃତ୍ୟ ନରଂ ଚୈବ ନରୋତ୍ତମଂ ଦେବୀ ସରସ୍ୱତୀ ବ୍ୟାସଂ ତतो ଜୟମୁଦୀରୟେତ୍। ଓଁ ନମୋ ଭଗବତେ ବାସୁଦେବାୟ ସ୍ୱାହା। ଇଦଂ ଭଗବତେ ବାସୁଦେବାୟ। ମୂକଂ କରୋତି ବାଚାଳଂ ପଙ୍ଗୁଂ ଲଙ୍ଘୟତେ ଗିରିଂ ଯତ୍କୃପା ତମହଂ ବନ୍ଦେ ପରମାନନ୍ଦ ମାଧବଂ। ଓଁ ନମୋ ଭଗବତେ ବାସୁଦେବାୟ ସ୍ୱାହା। ଇଦଂ ଭଗବତେ ବାସୁଦେବାୟ। କଳ୍ପତରୋର୍ଗଳିତଂ ଫଳଂ ସୁଖମୁଖାଦମୃତଂ ଜପ ସଂୟୁତଂ ପିବତୁ ଭାଗବତଂ ରସମାଳୟଂ ମୁହୁରଃ ରସିକା ଭୁବି ଭାବୁକାଃ। ଭଗବତେ ବାସୁଦେବାୟ ସ୍ୱାହା। ଇଦଂ ଭଗବତେ ବାସୁଦେବାୟ। ଓଁ ନମୋ ଭଗବତେ ବାସୁଦେବାୟ ସ୍ୱାହା। ଇଦଂ ଭଗବତେ ବାସୁଦେବାୟ। ଓಂ ଶୁକ୍ଲାମ୍ବରଧର ବିଷ୍ଣୁ ଶଶିବର୍ଣ୍ଣଂ ଚତୁର୍ଭୁଜ ପ୍ରସନ୍ନ ବଦନ ଧ୍ୟାୟେ ସର୍ବବିଘ୍ନ ପ୍ରଶାନ୍ତୟେ। ଓଁ ନମୋ ଭଗବତେ ବାସୁଦେବାୟ ସ୍ୱାହା। ଇଦଂ ଭଗବତେ ବାସୁଦେବାୟ। ବନ୍ଦେ ସର୍ବ କଲ୍ୟାଣଂ ଭାଜନଂ ସର୍ବଗାୟତେ ପ୍ରଜାପି ଶରଣଂ ହରି। ଓଁ ନମୋ ଭଗବତେ ବାସୁଦେବାୟ ସ୍ୱାହା। ଇଦଂ ଭଗବତେ ବାସୁଦେବାୟ। ଓଁ ନମୋ ଭଗବତେ ବାସୁଦେବାୟ ସ୍ୱାହା। ଇଦଂ ଭଗବତେ ବାସୁଦେବାୟ। ମାୟା ପୁତନା ଓଁ ନମୋ ଭଗବତେ ବାସୁଦେବାୟ ସ୍ୱାହା। ଇଦଂ ଭଗବତେ ବାସୁଦେବାୟ। ଭାଗବତ କଥିତଂ ଶ୍ରୀ ଓଁ ନମୋ ଭଗବତେ ବାସୁଦେବାୟ ସ୍ୱାହା। ଇଦଂ ଭଗବତେ ବାସୁଦେବାୟ। ଓଁ ନମୋ ଭଗବତେ ବାସୁଦେବାୟ ସ୍ୱାହା। ଇଦଂ ଭଗବତେ ବାସୁଦେବାୟ। ଓଁ ନମୋ ଭଗବତେ ବାସୁଦେବାୟ ସ୍ୱାହା। ଇଦଂ ଭଗବତେ ବାସୁଦେବାୟ। ଭଙ୍ଗ ଓଁ ନମୋ ଭଗବତେ ବାସୁଦେବାୟ ସ୍ୱାହା। ଇଦଂ ଭଗବତେ ବାସୁଦେବାୟ। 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 ଶ୍ରୀ ଆନନ୍ଦ ହରି ଜଗତର ମଙ୍ଗଳ ସେନ୍ଦ ହରି ଆହୁରି ଆନନ୍ଦ ହରି।